আজ ব্যাকরণ শাস্ত্র থেকে একটি শাস্ত্রার্থ আমরা শ্রবণ করব। গতকালও আমরা বলেছিলাম যে শাস্ত্রার্থ হচ্ছে প্রাচীন বিতর্ক পদ্ধতি। স্বামীজির অত্যন্ত প্রিয় একটি গ্রন্থ ছিল পতঞ্জলির মহাভাষ্য। শোনা যায় তিনি সম্পূর্ণ পতঞ্জলির মহাভাষ্য অধ্যয়ন করেছিলেন ভারত ভ্রমণের সময়। এই পতঞ্জলির মহাভাষ্যের একদম প্রথম অধ্যায়ে একটি বিষয়ের চর্চা অবতারণা হয়েছে। সেখানে বলা হচ্ছে, গতকাল আমরা শুনেছি মহারাজের ভাষণে, অনন্ত শব্দ, সেই শব্দকে জানার উপায় কি? ব্যাকরণ শাস্ত্রের অধ্যয়ন। ব্যাকরণ শাস্ত্র জানলে কি হবে? ব্যাকরণ শাস্ত্রের মাধ্যমে শব্দকে আমরা ভাঙতে পারি প্রকৃতি প্রত্যয় বিভাজন করে, এবং তার মাধ্যমে শব্দ সহজে জানা যায়। এই প্রসঙ্গে একটি অবান্তর বিষয় আসছে। একজন প্রশ্ন করছেন যে শব্দ জানলে তাতে পুণ্য লাভ হয়। শব্দ কেবল জানলেই চলবে, তাতেই পুণ্য লাভ হবে, নাকি শব্দের প্রয়োগের দ্বারা পুণ্য লাভ হবে? অর্থাৎ আমি শব্দের প্রকৃতি প্রত্যয় বিভাজন হয়তো জানি না, কিন্তু আমি কারো কাছ থেকে শুনে শুনে কতগুলো শব্দ শিখেছি, শব্দগুলি প্রয়োগ করছি। তো প্রয়োগে পুণ্য নাকি শব্দের জ্ঞানে পুণ্য, এই বিষয়ে একটি বিতর্কের অবতারণা হচ্ছে, সেটি বর্তমানে উপস্থাপন করা হচ্ছে। প্রলয় নন্দী এবং প্রীতম বেরা আমাদের আহ, বিভাগের দুইজন গবেষক খুব সংক্ষিপ্ত আকারে এটি উপস্থাপন করবেন। मूकं करोति वाचालं पंगुं लङ्घयते गिरिं यत्कृपा तमहं वन्दे परमानन्दमाधवम्। सभायां समुपस्थितेभ्यः समेभ्यः पूज्येभ्यः महाराजेभ्यः सश्रद्धं प्रणामाः विनिवेद्यन्ते। अपरे च ये सभायां समुपस्थिताः विशिष्टातिथयः विद्वांसः दर्शकाश्च तेभ्यः अपि सश्रद्धं प्रणामाः विनिवेद्यन्ते। महर्षि पतंजलिना विरचितस्य व्याकरण महाभाष्यस्य पश्पशान्निकस्थः शब्दानां ज्ञाने धर्मः उत प्रयोगे इत्येवं विषयः शास्त्रार्थद्वारा भवतां पुरस्तात् सम्प्रति समुपस्थाप्यते। भगवतो वेदस्य मुखस्थानीयेन व्याकरणशास्त्रेण शब्दानां साधुत्वं निश्चीयते। लोके वेदे च ये शब्दाः प्रयुज्यन्ते तेषामेव अन्वाख्यानम् अस्मिन् शास्त्रे विधीयते, तदनु तेषां साधुत्वं निश्चीयते। अतः व्याकरणशास्त्रं साधु शब्दान् वाख्यानाय एव वर्तते, तदेव व्याकरणशास्त्रस्य प्रयोजनं। धर्मलाभार्थं तु शास्त्रान्तरमेव शरणम् इति केचन उद्घोषयन्ति। रूपसाधनादि कठिन प्रक्रियासु भीतमनस्काः ईदृशाः न हि रक्षति डुक्रीकरणे इत्यादि भगवत् शंकराचार्य वचनं वैपरीत्येन व्याख्यापयन्तः अज्ञानान्धकारम् आलिङ्गन्ति। परन्तु तत्र इदं रहस्यम् अवश्यं वेद्यं यत् व्याकरणशास्त्रमपि धर्मसाधनं वर्तते। तथा हि समुद्घोषितं भर्तृहरिणा वाक्यपदीये इयं सा मोक्षमाणानाम् अजिह्वा राजपद्धतिः इति। अतएव खलु भगवान् भाष्यकारः महर्षिः पतञ्जलिः एकः पूर्वपरयोः इति सूत्रस्य भाष्ये स्पष्टं निर्दिशति। एकः शब्दः सम्यक् ज्ञातः सुप्रयुक्तः स्वर्गे लोके कामधुक् भवति। अर्थात् एकोऽपि शब्दः केनचित् सम्यक् ज्ञातः सुष्ठु प्रयुक्तश्चेत् सः अस्मिन् लोके स्वर्गलोके च सर्वविधान् कामान् लभते। भोः सत्यमेतत्। शब्दस्य ज्ञानप्रयोगाभ्यां धर्मसिद्धिः भवति, परन्तु अत्र ज्ञानप्रयोगयोः उभयोः अपि धर्मसाधनत्वेन निर्देशः कृतः। यत्र च एवं साधनद्वयस्य निर्देशो भवति, उभाभ्याम् अपि फलस्य सम्बन्धः न सम्भवति।
कस्यचित् एकस्य प्राधान्यम् इतरस्य च तदङ्गत्वम् इति तथा कर्तव्यं भवति। तदनन्तरं प्रधानेन फलसम्बन्धो जायते। एवं प्रकृतेऽपि ज्ञानप्रयोगाभ्यां धर्मसिद्धिः भवति इति यदि उच्यते तर्हि ज्ञानप्रयोगयोः मध्ये कस्यचित् एकस्य प्राधान्यं वक्तव्यम्, इतरस्य च तदङ्गत्वं निर्णेतव्यम्। अतः किं शब्दस्य ज्ञाने धर्मः, आहोस्वित् शब्दस्य प्रयोगे धर्मः इति अनयोः पक्षयोः मध्ये कश्चन एकः पक्षः अस्माभिः अवश्यम् आश्रयणीयः। अतः भवतां मते ज्ञानप्रयोगयोः मध्ये कस्य प्राधान्यं प्रतिभाति? अस्मन्मते तु ज्ञानप्रयोगयोः मध्ये ज्ञानस्यैव प्राधान्यं वर्तते। अर्थात् साधुशब्दानां ज्ञाने एव धर्मः। शब्दानां प्रयोगात् पूर्वं तत् ज्ञानं समेषाम् आवश्यकम्। ज्ञानपूर्वकमेव जनाः शब्दान् प्रयुञ्जते। अतः प्रकृति प्रत्ययादि विज्ञान पुरस्सरं साधु शब्द ज्ञानं यस्य वर्तते सः एव जनः धर्मेण युज्यते। परन्तु एवं ज्ञानेन धर्मः इति यदि प्रतिपाद्यते तर्हि ज्ञाता अधर्ममपि लभेत। यतोहि कश्चन साधुशब्दं जानाति चेत् सः तस्य शब्दस्य अपशब्दानपि जानीयात्। साधुशब्देन धर्मलाभः भवति, अपशब्दज्ञानेन अधर्मलाभः भवति। अतः तस्य अधर्मः अपि सम्भवति। किञ्च अत्र धर्मापेक्षया अधर्मः एव भूयान् जायते। यतोहि एकैकस्य शब्दस्य बहवः अपभ्रंशाः सम्भवन्ति। यथा लोके दृश्यते, शासनादिमदर्थे प्रयुक्तस्य गौः इति शब्दस्य गावी, गोणी, गोता, गोपतलिका इत्यादयः बहवः अपभ्रंशाः सन्ति। अतः अपशब्दानाम् आधिक्यात् अधर्मः अपि भूयान् जायते। अपि च ऋषयः अपि शब्दानां प्रयोगविषये एव नियमं कुर्वन्ति। ते सुरा हेलयो हेलय इति कुर्वन्तः पराबभूवुः इति। अत्र हे अरयः इति प्रयोगः, तत्र है है प्रयोगे है हयोः इति सूत्रेण प्लुते प्रकृतिभावे च हे अरयः इत्येव प्रयोक्तव्यमासीत्, तच्च न कृतम्। पुनः पदस्य द्विर्वचने कर्तव्ये वाक्यस्य द्विर्वचनं कृतं, रेफस्य स्थाने लकारः प्रयुक्तः इत्येतत् सर्वमपि अपशब्दभाषणम्। अतः असुराः अपशब्दानां प्रयोगेन अधर्मं प्राप्तवन्तः। एवं ऋषिभिः अत्र शब्दापशब्दयोः नियमः कृतः। ततश्च शब्दप्रयोगे धर्मः, अपशब्दप्रयोगे अधर्मः इति तत्त्वं लब्धम्। एवं अस्माभिरपि एवं वक्तुं शक्यते, वयं साधुशब्दान् प्रयुञ्ज्महे, धर्मं लभामहे, न कापि हानिः। भोः, तथा सरलोऽयं विषयः नास्ति। पश्यतु, भवतां मतानुसारं यदि शब्दानां प्रयोगे धर्मः, तर्हि यः कोऽपि जनः शब्दान् प्रयुङ्क्ते सः धर्मं सञ्चेष्यति। यः व्याकरणं पठित्वा शब्दप्रयोगं करोति तस्य प्रकृतिप्रत्ययादि ज्ञानं वर्तते। यश्च व्याकरणम् अपठित्वा शब्दप्रयोगं करोति तस्य तज्ज्ञानं न वर्तते। परन्तु इदानीं भवतां मते उभयोः अपि समानः धर्मः इति समायातम्। भोः, तद् भवतु नाम समेषां यदि धर्मलाभः भवति चेदपि तत्र भवतः कः मत्सरः? पश्यतु, अत्र अनुष्ठानं भवति, एते सर्वे आगताः, अनुष्ठानान्ते सर्वे वयमपि मोदकं लभामहे। इदानीम् अनुष्ठाने अनुपस्थितः बहिस्थः कश्चन जनः यदि आगत्य मोदकं स्वीकरोति, तत्र भवान् किमर्थं क्रुध्यति? भवान् सर्वेभ्यः मोदकं ददातु, मम न कोऽपि मत्सरः। परन्तु शब्दप्रयोगविषये ये व्याकरणज्ञानं प्राप्तवन्तः ते यत् फलं प्राप्नुवन्ति तत् समानमेव फलम् अवैयाकरणः कश्चन प्राप्नुयात् चेत् कृतश्रमस्य अकृतश्रमस्य च फलभेदासत्वात् कृतप्रयत्नस्य पुरुषस्य प्रयत्नः वृथा एव भवति। अतः न कोऽपि तत्र व्याकरणाध्ययने प्रवर्तेत। व्यवहारतः एव अनायासेन शब्दान् ज्ञात्वा तेषां प्रयोगेन धर्मं सञ्चेष्यन्ति। पश्यतु, कश्चन रोगः यदि कटुकौषधेन शमयितुं शक्यः, शीतशर्करयापि शमयितुं शक्यः, तत्र को वा मूर्खो रोगी कटुकौषधे प्रवर्तेत? अतः शब्दप्रयोगाय आवश्यकस्य शब्दज्ञानस्य व्यवहारतः शास्त्रान्तराद्वा प्राप्ति संभवे, व्याकरणे न कश्चित् प्रवर्तेत। न भो, तथा नास्ति। मन्ये भवता मम तात्पर्यं न गृहीतं। पश्यतु,
शब्दप्रयोगे धर्मलाभः ततः सर्वेपि शब्दप्रयोक्तारः धर्मं सञ्चेष्यन्ति। एतावता कृतप्रयत्नस्य अकृतप्रयत्नस्य च न कापि फलसाम्यापत्तिः। कुतः यः कृतप्रयत्नः सः अकृतप्रयत्नापेक्षया अधिकानेव साधुशब्दान् प्रयोक्ष्यते, ततः तस्य अधिकः एव धर्मलाभः। अतः फलगतं तारतम्यं तु भवत्येव। तेन यदि उच्यते शब्दानां प्रयोगे धर्मः तदा न कश्चित् दोषः। भोः, तर्हि अधीतव्याकरणाः प्रयोगदक्षाः अनधीतव्याकरणाः मूढाः इत्येव भवता प्रतिपाद्यते किल। परन्तु लोके विपरीतमपि दृश्यते। यथा कश्चन व्याकरणं न अधीतवान्, सः अपि परप्रत्ययात् शब्दान् ज्ञात्वा प्रयोगे दक्षः भवति इति दृश्यते लोके। यश्च व्याकरणम् अधीतवान् सः अपि कदाचित् मूर्खः, प्रयोक्तुम् अशक्यः, प्रयोगे दक्षः न भवति। एवम् अवैयाकरणः प्रयोगकुशलः प्रौढः मुग्धस्य वैयाकरणस्य अपेक्षया तत्र अधिकान् शब्दान् प्रयुङ्क्ते, अतः सः धर्मेण युज्यते। तस्मात् शब्दानां प्रयोगे धर्मः इति अयुक्तम्। तर्हि एवमस्तु, न ज्ञाने एव धर्मः नापि प्रयोगे एव, अर्थात् शब्दानां ज्ञानमात्रेण न धर्मलाभः नापि प्रयोगमात्रेण। कथमेवं? शब्दानां ज्ञाने प्रयोगे च धर्मलाभः इति खलु भगवान् भाष्यकारः प्रतिपादयति। अतः धर्मलाभे कश्चन उपायस्तु वक्तव्यः एव। भोः पश्यतु, अत्र शास्त्रार्थे वयं कलहं कृत्वा वृथैव वैरुतां प्राप्नुमः। एवं भवतु, अहं भवतः ज्ञानपक्षं स्वीकरोमि, भवान् मम प्रयोगपक्षं स्वीकरोतु। अत्र मध्यमः कश्चन पन्थाः स्यात्। तदेवमस्तु, शास्त्रपूर्वके प्रयोगे अभ्युदयस्तत्तुल्यं वेदशब्देन इति, अर्थात् न केवलं ज्ञाने धर्मः नापि केवलं प्रयोगे, अपि तु ज्ञानपूर्वकप्रयोगे एव धर्मः। तत्र यथा वेदोक्ता शब्दाः ज्ञानपूर्वकं प्रयुज्यन्ते चेत् ते फलवन्तः भवन्ति, तत्र प्रयोक्ता धर्मेण युज्यते। एवमेव लौकिकाः अपि शब्दाः यदि प्रकृतिप्रत्ययादि विभाग ज्ञानपूर्वकं प्रयुज्यन्ते तर्हि ते फलवन्तः स्युः। अथवा एवं चिन्तयतु, वेदोक्ता शब्दाः यदि धर्मशास्त्रोक्त नियमपूर्वकं प्रयुज्यन्ते तर्हि ते फलवन्तः भवन्ति। तद्वदेव देवदत्तः पचति इत्यादयः लौकिकाः शब्दाः अपि यदि प्रकृतिप्रत्ययादि विभाग नियमपूर्वकं प्रयुज्यन्ते तर्हि तेपि फलवन्तः स्युः। तत्रापि प्रयोक्ता धर्मेण युज्येत। एतावता किं समायातं? न ज्ञानेन धर्मः नापि केवलं प्रयोगेन, अपि तु ज्ञानपूर्वक प्रयोगे एव धर्मः। अत्र मया किं कृतं? प्रयोगस्य प्राधान्यं ज्ञानस्य च तदङ्गत्वं प्रतिपादितं। ततः प्रयोगेन एव फलस्य अर्थात् धर्मस्य सम्बन्धः कृतः। अत्र अयं विशेषार्थोऽपि लभ्यते। ज्ञानपूर्वकं प्रयुक्ताः लौकिकाः अपि शब्दाः वेदतुल्यशब्दाः एव भवन्ति। भवता सुष्ठु प्रतिपादितं, परन्तु मम यत् मतमासीत् शब्दानां ज्ञाने धर्मः, तत्तु इतोपि सम्यक् प्रतिभाति। तस्मात् मम तु सिद्धान्तः अयमेव यत् शब्दानां ज्ञाने धर्मः। अयि भोः, तत् कथं सम्भवति? मया किञ्चित् पूर्वमेव खलु तत् खण्डितं। तत्र उक्तं ज्ञाने धर्मः इति चेत् तथा अधर्मः, शब्दज्ञाने धर्मः, अपशब्दज्ञाने अधर्मः, अपशब्दानाम् आधिक्यात् भूयान् अधर्मः भवति। इदानीं तत् मतम् आश्रित्य भवान् कथं पुनः प्रतिपादयितुं शक्नोति? भवता मन्मतखण्डनाय या युक्तिः प्रदर्शिता सा तथा रुचिकरा नासीत्। वस्तुतः मया तदैव वक्तव्यमासीत्, परन्तु भवान् एवं महता यत्नेन मन्मतखण्डने उद्यतः। अतः तस्यां स्थितौ एव मया यदि विपरीतयुक्तिः दीयते तर्हि बेलूरमठस्य पावनभूमौ अस्यां भवतां मानं हन्येत। अतः तद् विचिन्त्य मया तदा न किञ्चित् उक्तं, परन्तु इदानीं सिद्धान्तः वक्तव्यः, अन्यथा सभ्याः चिन्तयेयुः यत् अहं दुर्बलः अस्मि। पश्यतु, वयं वैयाकरणाः शब्द प्रमाणकाः स्मः, अर्थात् वेदः यद् ब्रूते तदेव अस्माकं प्रमाणभूतं। तत्र वेदः एकः शब्दः सम्यक् ज्ञातः इत्यादिना शब्दज्ञाने धर्ममाः, हेलयः हेलयः इत्यादिना तु अपशब्दप्रयोगे अधर्ममाः। अतः अपशब्दज्ञाने अधर्मः इति तु वेदे कुत्रापि न प्रतिपादितम्।
एवं यः अशिष्टाप्रतिषिद्धः विषयः अर्थात यत् शास्त्रेण विहितमपि नास्ति शास्त्रेण निषिद्धमपि नास्ति तत् दोषाय न भवति अभ्युदयाय अपि न भवति। यथा पश्यतु, ब्रह्महत्या शास्त्रेण निषिद्धा अतः सा दोषाय, संध्यावन्दनं शास्त्रेण विहितम् अतः तत् अभ्युदयाय, परन्तु हसनं कण्डूयनम् इत्यादयः विषयाः शास्त्रेण विहिताः अपि न सन्ति शास्त्रेण निषिद्धाः अपि न सन्ति, अतः एतद् आचरणे दोषः अपि न जायते अभ्युदयः अपि न जायते। एवं अपशब्द ज्ञानमपि तथैव शास्त्र विहितमपि नास्ति शास्त्र निषिद्धमपि नास्ति, अतः अपशब्द ज्ञाने अधर्मः इति तु अयुक्तमेव। अपि च तत्र इदमपि वक्तव्यं यत् अपशब्द ज्ञानं शब्द ज्ञानस्य सहकारी कारणम्। यः जनः शासनादिमदर्थे गावी गोनी गोता गोपोतलिका इत्यादयः अपशब्दाः सन्ति इत्येवं वेत्ति सः अवश्यं जानीयात् यत् तस्मिन् अर्थे गोशब्दः साधुरिति। अतः शब्दज्ञानम् अपशब्दज्ञाननान्तरीयकम्, तस्मात् ज्ञाने धर्मः इत्यस्य तात्पर्यं भवता एवं ग्राह्यं यत् अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः इति। हो भवान् यत्किमपि वदतु, परन्तु तथापि भवतां मते तथा दार्ढ्यं न अनुभूयते। यतोहि वयं लोकेऽपि पश्यामः किल, यथा जलस्पर्शेन शुद्धता सम्पद्यते तथा पङ्कस्पर्शेन मालिन्यं सञ्जायते, एवमेव अत्रापि शब्दज्ञानेन धर्मः लभ्यते अपशब्दज्ञानेन अधर्मः लभ्यते इति तु अवश्यमेव स्वीकर्तव्यम्। भवान् समानं विषयं पौनः पुण्येन वदति, अपशब्दज्ञाने अधर्मः अपशब्दज्ञाने अधर्मः। मम कर्णयोः पीडा उत्पन्ना भोः। अस्तु, तुष्यतु दुर्जनः इति न्यायेन अहं क्षणम् अङ्गीकरोमि यत् अपशब्दज्ञाने अधर्मः। तथापि भवता कूपखानकन्यायः श्रुतो वा? कश्चन कूपखानकः यदा कूपं खनति तस्मिन् काले तस्य शरीरं मृदा पांसुभिश्च अवकीर्णं जायते, परन्तु यदा कूपखननानन्तरं ततः जलं निर्गच्छति तेन जलेन तस्य मालिन्यं नश्यते शुद्धताधिक्यं च अवाप्यते। एवं अपशब्दज्ञाने अधर्मः उत्पद्यते चेदपि शब्दज्ञाने यः धर्मः तेन धर्मेण अपशब्दज्ञानज अधर्मः निर्घानिष्यते, भूयसा च अभ्युदयेन योगो भविष्यति। अतः अपशब्दज्ञाने अधर्मः उत्पद्यते चेदपि न काचित् हानिः अस्माकम्। आम्, तर्हि भवतां मते इदानीम् अयं सिद्धान्तः शब्दज्ञाने एव धर्मः इति खलु? एवम्। इदानीं तर्हि मया नाम यत् अस्माभिः आलोचितम् आचार्यनियमः, ऋषिभिः शब्दप्रयोगविषये नियमः कृतः, ते सुरा हेलयो हेलय इति कुर्वन्तः परा बभूवुः इति तत्र यच्च तत्त्वं लब्धं, शब्दप्रयोगे धर्मः अपशब्दप्रयोगे अधर्मः, तस्य नियमस्य का गतिः स्यात्? भवता सत्यमुक्तम्। शब्दप्रयोगे धर्मः इति तु नियमः वर्तते एव, परन्तु भवता इदम् अवश्यम् अवधेयं सः नियमः याज्ञे कर्मणि एव वर्तते। अर्थात् यज्ञे यदि अपशब्दप्रयोगः अथवा शब्दप्रयोगः तेन धर्मः भवति इति नियमः। तत्र एवं श्रूयते, यर्बाणः इति तर्बाणः इति नाम्ना ऋषयः आसन्। ते तत्र भवन्तः ऋषयः यद्वानः तद्वानः इति प्रयोक्तव्ये यर्वाणः तर्वाणः इति प्रयोगम् आचरितवन्तः। एवं तैः ऋषिभिः अपशब्दप्रयोगः कृतः, परन्तु तैः अधर्मः न लब्धः, यतोहि ते इमम् अपशब्दप्रयोगं यज्ञे कर्मणि न कृतवन्तः। असुरास्तु हेलयः हेलयः इत्यादीन् अपशब्दान् यज्ञे प्रयुक्तवन्तः, अतः ते पराभूताः। तस्मात् इत्थं विवेकः कर्तव्यः यत् यज्ञकर्मणि शब्दप्रयोगे धर्मः, अन्यत्र सर्वत्र शब्दज्ञाने धर्मः इति। शोभनमेतत् सुष्ठु ज्ञातम्। इदानीं तर्हि अयं सिद्धान्तः वक्तव्यः, लौकिकप्रयोगे यज्ञादिकर्मसु च शब्दज्ञाने धर्मः, शब्दप्रयोगे धर्मः इति यदि उच्यते तत् केवलं यज्ञादिकर्मसु एव संगच्छते, तदेव खलु? एवम्। अस्तु, तर्हि अत्रैव वयं एतदुक्त्वा समापयामः। अत्रैव अयं शास्त्रार्थः विरम्यते।